श्रीमत् वाल्मीकि रामायण सुंदरकांडम सर्गम 22 द्वाविंशः सर्गः। सीताया वचनं श्रुत्वा परुषं राक्षसादिभः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यता सान्त्वयिता वश्यस्त्रीणां तता यता यता प्रियं वक्ता परिबोधस्तता तता सन्नियच्छति मे क्रोधं त्वयि कामः समुद्दितः द्रवतो मार्गमासाद्य हयानिव सुसारधिः वामः कामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिंस्त्वनुक्रोशः स्नेहश्च किल जायते एतस्मात् कारणान्नत्वां गातयामि वरानने वदार्हाम् अवमानार्हां मिथ्या प्रव्रज्जिते रतां परुषानीह वाक्यानि यानि यानि प्रवीशि मां तेषु तेषु वदो युक्तस्तव मैथिलिदारुणः एवमुक्त्वा तु वैदेही रावणो राक्षसादिभः क्रोधसंभ्रमसंयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासौ रक्षितव्यौ मे यो वदिस्ते मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनी ऊर्ध्वं द्वाभ्यां तु मासाभ्यां भर्तारं मामनिच्छति मम त्वां प्रादराशार्थम् आरबन्दे महानसे तां दर्ज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ता विषेदुर्विकृतेक्षणाः ओष्टप्रकारैरपरा वक्त्रनेत्रैर्ततापराः सीतामाश्वासयामासुः तर्जितां तेन रक्षसां ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्महितं वाक्यं वृत्तसौन्दीर्यगर्वितं नूनं न ते जनः कश्चित् अस्ति निःश्रेयसे स्थितः निवारयति यो न त्वां कर्मणोऽस्माद् विगर्हितात् मां हि धर्मात्मनः पत्नीं शचीमिव शचीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापिकः राक्षसादमरामस्य भार्याम् अमिततेजसः उक्तवानसि यत्पापं क्व कदस्तस्य मोक्ष्यसे यथा तृप्तश्च मातङ्गः शशश्च सदृशोदी तथा द्विरदवद्रामः त्वं नीचशशवत्स्मृतः सत्त्वमिक्ष्वागुनादं वै क्षिपन्निह न लज्जसे सक्षुहोर्विषयं तस्य न तावदूपकच्चसि इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले क्षितौ न पतिते कस्मान् मामनार्य निरीक्षतः तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मां ते न जिह्वा व्यवशीर्यते असन्देशात्तु रामस्य तपसश्चानुबालनात् न त्वां कुर्मिदशग्रीव भस्म भस्मार्हतेजसा नापहर्तुमहं शक्या तस्य रामस्य धीमतः विधिस्तव वदार्ताय विहितो नात्र संशयः।
शूरेण दनदः भ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माद्दि दारचौर्यं त्वया कृतम्। सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूरे जानकीम् अन्ववैक्षत। नीलजीमूत संकाशो महाभुजशिरोधरः सिंहसत्त्वगदिश्रीमान् दीप्तजिह्वाह्रलोचनः चलाग्रमगुडप्रांशुः चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरः तप्ताङ्गदविभूषणः श्रोणिसूद्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनत्तेन भुजगेनेव मन्दरः ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेही कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्ग इव निःश्वसन् अनयेनाभिसम्पन्नम् अर्थहीनम् अनुव्रते नाशयाम्यहमद्यत्वां सूर्यस्यन्त्यामिव ऊजसा इत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्दिदेश ततः सर्वा राक्षसीर्घोरदर्शनाः एकाक्षीम् एककर्णां च कर्णप्रवरणां तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीम् अकर्णिकां हस्तिपाद्यश्वपाद्यौ च गोपादीं पादचूलिकां एकाक्षीं एकपादीं च मृदुपादीम् अपादिकाम् अतिमात्रशिरोग्रीवाम् अतिमात्रकुचोदरीम् अतिमात्रास्य नेत्रां च दीर्घजिह्वाम् अजिह्विकाम् अनासिकां सिंहमुखीं गोमुखीं सुगरीमुखीं यथा मत्वशका सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्यः सर्वा क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीं दण्डस्योत्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यदर्जयत् उपगम्य ततः क्षिप्रं राक्षसी धान्यमालिनी परिष्वज्य दशग्रीवम् इदं वचनमब्रवीत् मया क्रीडमहाराज सीतया किं तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनमस्या महाराज न दिव्यान् भोगसत्तमान् विदधात्यमरश्रेष्ठस्तव बाहुबलार्जितान् अकामां कामयानस्य शरीरम् उपतप्यते इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना एव मुक्तस्तु राक्षस्या समुत्क्षिप्तस्ततो बली
प्रहसन्मेघसङ्काशो राक्षसस्सन्न्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेशनिवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्य दशग्रीवं विविशुस्तद्गृहोत्तमम्। लास्ट श्लोक मोक्षाब्दिरागम। समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभर्त्स्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव वेश्म प्रविवेशभास्वरम्। इति श्रीमत्रामायणे सुन्दरकाण्डे द्वाविंशः सर्गः।